ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं
तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं त्रिलोकेशं तं नमामि
देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूत्रं